गणेशपुराणम् क्रीडाखण्ड 59तमोऽध्यायः। देवदैत्ययुद्धम्। कवच ततो देवान्तकोऽतीव विस्मितो तर्कयत्तदा यथा मया माया क्रियते स्ये निवृत्तये तथाप्ययं बालो दर्शयत्येव पौरुषम् कदायं निधनं यायात् कदा स्वप्स्ये गतश्रमः इत्येवं चिन्तयाविष्टो धनुसज्जमथाकरोत् अभिमन्त्र्य शरं घोरं विससर्ज विनायके ससायको बाणवर्षम् अनन्तं कृतवान् विभो शक्तिं च निर्ममे घोरां त्रैलोक्यग्राससागसाम् ददर्श विघ्नराजस्ता तदङ्के दैत्यपुङ्गवम् वर्षन्तं शरजालानि तीक्ष्णानि सुबहून्यपि ततोऽष्टसिद्धयः शोघ्रम् उड्डीय बलवत्तरम् दध्रुस्तां सहसा शक्तिम् आनिन्युस्तां विनायकम् आनीयमाना साहस्तान् निःसृत्याथ पलायिता रोषात्तवेर्दैत्यपतेराणायीस कचग्रहात् अणीमाणं ततो दैत्यो जघान मुष्टिना दृढम् मुष्टिघातं समासाद्य मूर्छिता निपपातः लघिमा गरिमा चाथ वशीमा तं महासुरं यावल्लत्ता प्रहारैस्तु निजघ्नोस्तावदेवैः दैत्येन विधृतवेगाच्चरणेषु पृथक् पृथक् यावदास्फालयेत्पृथ्व्यां निःसृतास्तावदेवताः प्राकाम्यं चैव भूतिश्च जघ्नतुस्तं ततो बलात् पपातः भूतले दैत्यो वमन्नग्निं मुखात्ततः क्षणाल्लभ्य ततः संज्ञामारुरोह हयं दृढम् शस्त्रपाणेर्वायुवेगो निजघान विनायकम् दृढासि घाताद्देवोत किञ्चिन्मूर्च्छामवाप्तवान् निमेषात् सुविधानोऽभूत् अधावद्दैत्यनायकम् हिरण्यकशिपुं विष्णुर्यथावृत्रं शचीपतिः शरं च कमलं पाशम् अङ्कुशं च तुखरैः बिभ्राण शुशुभे वीरश्रिया परमया ज्वलन् गर्जित्वा घनवद्देवो जघान दैत्यपुङ्गवम् चतुर्भिरायुधैर्वेगान् न चचाल तथापि सः आश्चर्यं परमं प्राप दृष्ट्वा शस्त्रं वृत्तार्तताम् वज्रात्सारतरं मेने दैत्यदेहं विनायकः
ततो देवो राक्षसस्य धूम्राक्ष्यस्य महायुधम् वज्रं सञ्चूर्णयन् सूर्यं मण्डलादागतं तु यत् तदादायाहनत्तेन दैत्यं तच्च तथाभवत् न रोमापि च चालास्य तदप्याश्चर्यमुत्तमम् ततो नानाशस्त्रघातैर्जघ्नतुस्तौ परस्परम् मस्तके पृष्ठभागे च हृदये बाहुमण्डले ततो शस्त्रविघातेन जातो वह्निर्वसुन्धरा ददाह न च तौ भीतो युद्धमेवान्वपद्यतम् निशीते तमसा व्याप्ते विरामं न समीयतुः ततः कृत्रिमदीप्त्यातो परस्परम् अयुध्यताम् ततो मायां रौद्रकेतुश्चक्रे सुरविमोहिनीम् अदितिं सुन्दरां कृत्वा दैत्यहस्ते न्यवेशयत् पद्मनेत्रां पीनकुचां कुङ्कुमारक्तमालिकां मुक्तारां सुवलयां दिव्यां शुकविराजिताम् लावण्यलहरीं रुक्मविलसद्दिव्यकञ्चुकां विनायकं निरीक्ष्यैव रुरोद दैत्यहस्तगां धावेति तं प्राह त्रासिताहं किमीक्ष्यसि एवं ब्रुवत्या दैत्योऽस्याश्चिच्छेद कञ्चुकीं बलात् अंशुकं च चक्रशास्य मदेनाविष्टचेतसा उच्चैरुवाच देवं सा क्व गता पुरुषार्थथा लोकलज्जा भयान्मां त्वं निस्नेहाशो विमोचय विनायको निरीक्ष्यैतां बाष्पकण्ठो रुषान्वितः न सस्मार विचारं स शस्त्राणि जगलुक्करात् शुशोच मम मातेयं कथमस्य करे गता दिग्जन्मयस्य जननी गतावस्थां दुरत्यया देवानां जननी चैव सम्प्राप्ता दुष्टसङ्गतिम् काशीराजोऽपि तं दृष्ट्वा शोचन्तं गणनायकम् स्वयं शुशोच बहुधा लोकोऽपि नगरे स्थितः ततो देवान्तको देवं जगरे बहुधा तदा दिग्जन्म पौरुषं तेज्य न प्राणं त्यजसे कथम् निर्लज्जोऽसि मुखं लोके दर्शयस्येव योधुना त्वत्समीपं हनिष्ये स्याः शिरकायात् कलाधुना कवच इति तं निष्ठुरं वाक्यं श्रुत्वा देवो विनायकः तर्कयामास मनसि सत्यमेव वदत्ययं प्राणत्यागाय किं कार्यं विषं वा पाशबन्धनम् उदरे शस्त्रसङ्घातः
कार्यो वा मृत्युहेतवे इत्थं यावच्चिन्तयते दुःखशोकसमन्वितः तावदाकाशवाणीं स शुश्राव च विनायकः सोवाच मायेयं रचितदेव दैत्येन दुष्टबुद्धिना अवधेहिरणं यत्तो भूत्वा जयी निजं रिपुं ततः स सावधानो भूत् ज्ञात्वा मायामयीं तु ताम् जहर्ष च महाबुद्धिर्दैत्यं हन्तुं प्रचक्रमे स्मृत्वा च तद्वरं शम्भो दत्तं तस्मै दुरात्मने उषःकालं विना सर्वशस्त्रास्त्राणि वृथा त्वयि एवं तस्य वरं ज्ञात्वा प्रातर्युद्धाय निर्ययो दैत्योऽपि पुरतोपश्यत् युद्धान्ते तं विनायकम् आरक्तनयनं भ्राजन् मुकुटं कुण्डलोज्ज्वलम् दन्तप्रकाशरुचिरं मुक्तादामविभूषितम् दिव्याम्बरं सुधामानं व्योमस्पृक्पुष्करं विभुम् दृष्ट्वा देवान्तकोरूपं विभाय च विसस्मरे अर्धं नरशरीरं किम् अर्धं गजसमं परम् अर्धं नरशरीरं किम् अर्धं गजसमं परम् इति श्रीगणेशपुराणे क्रीडाखण्डे 59तमोऽध्यायः।